द्वात्रिंशः सर्गः। हनूमन्मन्त्रः। अङ्गदस्य वचः श्रुत्वा सुग्रीवः सचिवैः सह लक्ष्मणं कुपितं श्रुत्वा मुमोच सनमात्मवान्। सचिवानब्रवीद्वाक्यं निश्चित्य गुरुलाघवं मन्त्रज्ञान् मन्त्रकुशलो मन्त्रेषु परिनिष्ठितान्। न मे दुर्व्याहृतं किञ्चिन्नापि मे दुर्निष्ठितं। लक्ष्मणो राघवभ्राता क्रुद्धः किमिति चिन्तये। असुहृद्भिर्ममामित्रैर्नित्यमन्तरदर्शिभिः मम दोषान् सम्भूतान् श्रावितो राघवानुजः। अत्र तावद्यथा बुद्धिः सर्वैरेव यथाविधि भावस्य निश्चयस्तावद् विज्ञेयो निपुणं शनैः। न खल्वस्ति ममत्रासो लक्ष्मणान्नापि राघवात् मित्रं तु स्थान कुपितं जनयत्येव सम्भ्रमं। सर्वथा सुकरं मित्रं दुष्करं परिपालनम् अनित्यत्वात्तु चित्तानां प्रीतिरल्पेऽपि भिद्यते। अतो निमित्तं त्रस्तोऽहं रामेण तु महात्मना यन्ममोपगतं शक्यं प्रतिकर्तुं न तन्मया। सुग्रीवेणैव मुक्तस्तु हनुमान् मारुतात्मजः उवाच स्वेन तर्केण मध्ये वानरमन्त्रिणां सर्वथा नैतदाश्चर्यं यस्त्वं हरिगणेश्वर न विस्मरसि सुस्निग्धमुपाकारकृतं शुभं। राघवेण तु वीरेण भयमुत्सृज्य दूरतः त्वत्प्रियार्थं हतो वाली शक्रतुल्यपराक्रमः। सर्वथा प्रणयात् क्रुद्धो राघवो नाथ संशय भ्रातरं सम्प्रहितावान् लक्ष्मणं लक्ष्मीवर्धनं। त्वं प्रमुत्तो न जानीषे कालं कालविदां वर फुल्लसप्तच्छतश्यामा प्रवृत्ता तु शरच्छिवा निर्मलग्रहनक्षत्राद्यौः प्रनष्टबलाहका प्रसन्नाश्च दिशः सर्वाः सरितश्च सरांसि च प्राप्तमुद्योगकालं तु नावैषी हरिपुङ्गव। त्वं प्रमत्त इति व्यक्तं लक्ष्मणोऽयमिहागतः आर्तस्य हृतदारस्य परुषं पुरुषान्तरात् वचनं मर्षणीयन्ते राघवस्य महात्मनः कृतापराधस्य हितेनान्यत् पश्याम्यहं क्षमम्। अन्तरेणाञ्जलिं बद्ध्वा लक्ष्मणस्य प्रसादनात् नियुक्तैर्मन्त्रिभिर्वाच्योह्यवश्यं पार्थिवो हितम्। अत एव भयं त्यक्त्वा ब्रवीम्यवधृतं वचः अभिक्रुद्धः समर्थो हि चापमुद्यम्य राघवः सदेवासुरगन्धर्वं वशे स्थापयितुं जगत् न सक्षमः कोपयितुं यः प्रसाद्य पुनर्भवेत्। पुनर्वोपकारं स्मरता कृतज्ञेन विशेषितः तस्य मूर्ध्ना प्रणम्यत्वं सपुत्रः स सुहृज्जनः। राजंस्तिष्ठ स्वसमये भर्तुर्भाव एव तद्वशे न राम रामानुजशासनं त्वया कपीन्द्रयुक्तं मनसाप्यपोहितं। मनोहिते ज्ञास्यति मानुषं बलं स राघवस्यास्य सुरेन्द्रवर्चसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनूमन्मन्त्रो नाम 32 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।